நானும் வந்து உட்காந்துட்டு கேட்கறதுக்கு कार्यशेषमचिन्तयत् किन्न कल्पवशिष्टं मे कर्तव्यमहसाम्प्रदं यदेषां प्रकृसां भूयः सन्तापनजननं भवेत् वर्णं तावत् प्रमथं प्रकृष्टा राक्षसाः बलैकदेशः क्षपिनः शेषं दुर्गविनाशनं दुर्गे विनाशने कर्म भवेत् सकपरिश्रमम् अल्पयत्नेन कार्ये नमस्य मनश्रमः योग्यजपमलाङ्गूले दीप्यते हत्यवाहनः अस्य सन्दर्पणं न्याय्यं कर्तुमे बृहत्तमैः ततः परिपाक्लासवितो यतः वनाग्रेषु लङ्काजवितमहाकवि विहाराक्षसानां मुद्यानानि च वानरः दीक्षमानो संत्रस्तः प्रासादां च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र सनिक्षिप्य श्वसनेन समोबलि ततोऽन्यत्पुत्रदेवेश्च महापार्श्वस्य वीर्यवान् मोहनमनग्निं कालानकोपं वज्रदंष्टतता प्रवेशमहाकविः शुक्रस्य च महातेजसारणस्य धीमतः तथा जम्बुमानि सुमैत्रदाः रश्मिकेतोश्च भवनं सूर्यसत्रोस्तथैव च क्रस्वकर्णस्तदंष्ट्रस्य रोमसस्य रक्षसः इन्दोन्मत्तस्य मत्तस्य त्वजग्रीवस्य रक्षसः विद्युच्चित्तस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य सोनिताक्षस्य चैव हि कुम्भकर्णस्य भवनुन्नकराक्षस्य चैव हि नरात्यकस्य कुम्भस्य निकुम्भस्य दुरात्मनः वर्जयित्वा महातेजमभीषणगृहं प्रति क्रमवानं क्रमेणैष ददाहरिदेश महार्येषु भुवनेषु भवनेषु महायशाः गृहेष्वर्थिमतां वृद्धं ददाह स महाकविः सर्वेषां समतिक्रम्य राक्षसेन आससादात् लक्ष्मीवान् रावणस्य निवेशनम् ततस्तस्मिन् गृहे मुख्ये नानारत्नानि विभूषिते वेदमङ्गलसङ्काशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं ददान हनुमान् वीरो युगान्ते चिरतो यथा श्वसनेन संयोगादतिवेगो महाबलः कालाग्निरवसन्दीप्तः प्रावर्ततहुतासनः प्रबुद्धमग्निम्बवनस्तेषु वेस्मत्प्रचारयत् अभूत् तत्र संयोगादतिवेगो हुतासनः तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि प्रशीर्यन्तरत्रवन्ति महान्ति च तानि भग्नविमानानि निवेदन्तरणीतले भवनानि वसिद्धानां पुण्यसंक्षये सञ्जज्ञे तु मनःशब्दो राक्षसानां प्रधावतां सदृशस्य परित्राणे भग्नोत्साहोर्जिताश्रियं नूनवेषोऽग्निराजातः कविरूपेण हायति क्रन्दन्त्यः सहसापेतस् தனந்தரஸ்திரியா ஒவ்வொருத்தரும் ஓடுறாங்க தன்னுடைய வீடு எரியுது தன்னுடைய வீடு எடுத்து பறிக்கிறாங்க ஓடிட்டு இருக்காங்க. நீங்க மத்தியானம் கூட ஏதோ மெசேஜ் விட்டு அங்கே உள்ள வந்து சிட்டிக்குள்ள ஏதோ வந்து இது வந்தது அப்படின்னு சொல்லிட்டு